श्रीमन्नारायणीयं सप्तत्रिंशत्तमं दशकं कृष्णावतारप्रसङ्गवर्णनम्। सान्द्रानन्दतनोहरे ननु पुरा दैवासुरे सङ्गरे त्वत्कृतापि कर्मशेषवशतो ये तेन याता गतिं तेषां भूतलजन्मनां दितिभुवां भारेण दूरार्दिता भूमिः प्राप विरिञ्चमाश्रितपदं देवैः पुरैवागतैः हा हा दुर्जनभूरिभारमथितां पाथो निधौ पातुकां एतां पालय हन्त मे विवशतां सम्पृच्छ देवानिमान् इत्यादि प्रचुरप्रलापविवशाम् आलोक्य धाता महीं देवानां वदनानि वीक्ष्य परितो दध्यौ भवन्तं हरे ऊचे चाम्बुजभूरमूनयिसुरा सत्यन्धरित्र्या वचः नन्वस्या भवतां च रक्षणविधौ दक्षो हि लक्ष्मीपतिः सर्वे शर्वपुरःसरा वयमितो गत्वा पयोवारिधिं नत्वा तं स्तुमहे जवादिति ययुः साकं तवाकेतनम् ते मुग्धानिलशालिदुग्धजलधेस्तीरं गता सङ्गताः यावत् त्वत्पदचिन्तनैकमनसस्तावत् स पाथो जभूः त्वद्वाचं हृदये निशम्य सकलानानन्दयन्नूचिवान् आख्यातः परमात्मना स्वयमहं वाक्यं तदाकर्ण्यतां जाने दीनदशामहं दिविशदां भूमेश्च भीमैर्नृपैः तत्क्षेपाय भवामि यादवकुले सोऽहं समग्रात्मना देवा वृष्णिकुले भवन्तु कलया देवाङ्गनाश्चावनौ मत्सेवार्थमिति त्वदीयवचनं पाथो जभूरुचिवान् श्रुत्वा कर्णरसायनं तव वचः सर्वेषु निर्वापितस्वान्तेष्वीश गतेषु तावककृपापीयूषतृप्तात्मसु विख्याते मधुरापुरे किल भवत्सान्निध्यपुण्योत्तरे धन्यान् देवकनन्दनामुदवहद् राजा सशूरात्मजः उद्बाहावसितौ तदीयसहजः कंसोऽथ सम्मानयन् एतौ सूततया गतः पथिरथे व्योमोत्थया त्वद्गिरा अस्यास्त्वामतिदुष्टमष्टमसुतो हन्तेति हन्तेरितः सन्त्रासात् स तु हन्तुमन्तिकगतां तन्वीं कृपाणीमधात् गृह्णानश्चिकुरेषु ताङ्खलमतिः शौरेश्चिरं सान्त्वनैः नो मुञ्चन् पुनरात्मजार्पणगिरा प्रीतोऽथ यातो गृहान् आद्यं त्वत्सहजं तथार्पितमपि स्नेहेन नाहन्नसौ दुष्टानामपि देवपुष्टकरुणा दृष्टा हि धीरे कदा तावत्त्वन्मनसैव नारदमुनिः प्रोचे स भोजेश्वरं यूयं नन्वसुरासुराश्च यदवो जानासि किन्न प्रभो मायावी सहरिर्भवद्वधकृते भावी सुरप्रार्थनात् इत्याकर्ण्य यदूनुदूधुनदसौ शौरेश्च सूनूनहन् प्राप्ते सप्तमगर्भतामहिपतौ त्वत्प्रेरणान्मायया नीते माधवरूपिणीं त्वमपि भोः सच्चित्सुखैकात्मकः देवक्या जठरं विवेशिथ विभो संस्तूयमानः सुरैः सत्वं कृष्णविधूय रोगपटलीं भक्तिं परां देहि मे नारायणाखिलगुरो भगवन्नमस्ते।